स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतार वरिष्ठाय रामकृष्णाय ते नमः। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हिय सर्वविद्यास्वरूपां ताम् शारदां प्रणमाम्यहम्। नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। तस्मै श्री गुरवे नमः। गणपति स्तोत्रम देन थर्ड चैप्टर थर्ड वल्ली भृगुवल्ली तैत्तिरीय उपनिषत् रिपीटेशन लाइन बाय लाइन फॉर प्रैक्टिस। श्रीगुरुभ्यो नमः। हरिः ॐ। गणानां त्वा गणपतिगं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणा ब्रह्मणस्पत आर शृण्वन्नोतिभिस्सि दसादनम् महागणपतये नमः। ॐ सहनाभवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधितमस्तु मा विद्विषावहै। ॐ शान्तिशा शांति हरि ओ। प्लीज रिपीट। भृगुर्वै वारुणी वरुणं पितरमुपससार अधीहि भगवो ब्रह्मेति तस्मायेतत् प्रोवाच अन्नं प्राणं चक्षुश्रोत्रं मनो वाचमिति तगं होवाच यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत्प्रयन्त्यभिसंविशन्ति तद्विजिज्ञासस्व तद्ब्रह्मेति सतपोतप्यत सतपस्तप्त्वा अन्नं ब्रह्मेति व्यजानात् अन्नाद्येव खल्विमानि भूतानि जायन्ते विमानि भूतानि जायन्ते अन्नेन जातानि जीवन्ति अन्नं प्रयन्त्यभिसंविशन्तीति
तद्विज्ञाय पुनरेव वरुणं पितरमुपससार अधीहि भगवो ब्रह्मेति तगुं होवाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति सतपो तप्यत सतपस्तप्त्वा प्राणो ब्रह्मेति व्यजानात् प्राणाद्येव खल्विमानि भूतानि जायन्ते प्राणेन जातानि जीवन्ति प्राणं प्रयन्त्यभिसंविशन्तीति तद्विज्ञाय पुनरेव वरुणं पितरमुपससार अधीहि भगवो ब्रह्मेति तगुं होवाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति सतपो तप्यत सतपस्तप्त्वा मनो ब्रह्मेति व्यजानात् मनसो एव कल्विमानि भूतानि जायन्ते मनसा जातानि जीवन्ति मनः प्रयन्त्यभिसंविशन्तीति तद्विज्ञाय पुनरेव वरुणं पितरमुपससार अधीहि भगवो ब्रह्मेति तगुं होवाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति सतपो तप्यत सतपस्तप्त्वा विज्ञानं ब्रह्मेति व्यजानात् विज्ञानाद्येव कल्विमानि भूतानि जायन्ते विज्ञानेन जातानि जीवन्ति विज्ञानं प्रयन्त्यभिसंविशन्तीति तद्विज्ञाय पुनरेव वरुणं पितरमुपससार अधीहि भगवो ब्रह्मेति तगुं होवाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति सतपो तप्यत सतपस्तप्त्वा आनन्दो ब्रह्मेति व्यजानात् आनन्दाद्येव खल्विमानि भूतानि जायन्ते आनन्देन जातानि जीवन्ति आनन्दं प्रयन्त्यभिसंविशन्तीति सैषा भार्गवी वारुणी विद्या परमे व्योमन् प्रतिष्ठिता य एवं वेद प्रतितिष्ठति अन्नवानन्नादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन
महान कीर्त्या अन्नम न निंद्यात् तद्व्रतम् प्राणो वा अन्नम् शरीरमन्नादम् प्राणे शरीरं प्रतिष्ठितम् शरीरे प्राणप्रतिष्ठितः तदेतदन्नमन्ने प्रतिष्ठितम् स येतदन्नमन्ने प्रतिष्ठितं वेद प्रतितिष्ठति अन्नवानन्नादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् कीर्त्या अन्नम न परिचक्षीत तद्व्रतम् आपो वा अन्नम् ज्योतिरन्नादम् अप्सु ज्योतिः प्रतिष्ठितम् ज्योतिष्यापः प्रतिष्ठिताः तदेतदन्नमन्ने प्रतिष्ठितम् स येतदन्नमन्ने प्रतिष्ठितं वेद प्रतितिष्ठति अन्नवानन्नादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् कीर्त्या अन्नं बहुकुर्वीत तद्व्रतं पृथिवी वा अन्नं आकाशो नादः पृथिव्यामाकाशप्रतिष्ठितः आकाशे पृथिवी प्रतिष्ठिता तदेतदन्नमन्ने प्रतिष्ठितम् स येतदन्नमन्ने प्रतिष्ठितं वेद प्रतितिष्ठति अन्नवानन्नादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् कीर्त्या न कञ्चन वसतौ प्रत्याचक्षीत तद्व्रतं तस्माद्ययाकया च विधया बह्वन्नं प्राप्नुयात् ययाकया च विधया बह्वन्नं प्राप्नुया आराध्यस्मा अन्नमित्याचक्षते एतद्वै मुखतो नगम् राद्धम् मुखतोऽस्मा अन्नगम् राध्यते एतद्वै मध्यतो नगम् राद्धम् मध्यतोऽस्मा अन्नगम् राध्यते एतद्वा अन्ततो नगम् राद्धम् अन्ततोऽस्मा अन्नगम् राध्यते य एवं वेद क्षेम इति वाचि योगक्षेम इति प्राणापानयोः कर्मेति हस्तयोः गतिरिति पादयोः
विमुक्तिरिति पायौ इति मानुषी समाज्ञाः अत दैवीः तृप्तिरिति वृष्टौ बलमिति विद्युति यशयति पशुषु ज्योतिरिति नक्षत्रेषु प्रजातिरमृतमानन्द इत्युपस्थे सर्वमित्याकाशे तत्प्रतिष्ठेत्युपासीत प्रतिष्ठावान् भवति तन्मह इत्युपासीत महान् भवति तन्मन इत्युपासीत मानवान् भवति तन्नम इत्युपासीत नम्यन्ते स्मै कामाः तद्ब्रह्मेत्युपासीत ब्रह्मवान् भवति तद्ब्रह्मणः परिमर इत्युपासीत पर्येण म्रियन्ते द्विषन्तः सपत्नाः पर्येण म्रियन्ते द्विषन्तः सपत्नाः म्रियन्ते द्विषन्तः सपत्नाः पर्ये ए प्रिया भ्रातृव्याः सयश्चायं पुरुषे यश्चासावादित्ये स एकः सय एवंवित् अस्मान् लोकात् प्रेत्य एतमन्नमयमात्मानमुपसङ्क्रम्य एतं प्राणमयमात्मानमुपसङ्क्रम्य एतं मनोमयमात्मानमुपसङ्क्रम्य एतं विज्ञानमयमात्मानमुपसङ्क्रम्य एतमानन्दमयमात्मानमुपसङ्क्रम्य इमान् लोकान् कामान्नीकामरूप्यनुसञ्चरन् लोकान् कामान्नीकामरूप्यनुसञ्चर एतत्सामगायन्नास्ते नौ three seconds till I stop you should not start patience okay ha mein three 1 2 3 counts then second ha three counts third ha three counts like that two means two counts 2 seconds just two ha woo ha woo ha woo अहमन्नम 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 अहमन्नादो ओहमन्नादो ओहमन्नादः नादो अहमन्नादो अहमन्नादः दिस अहमन्नादो ओनली टू काउंट्स अहमन्नादो ओहमन्नादो ओहमन्नादः नादो अहमन्नादो ओहमन्नादः
अहग श्लोक कृत अहग श्लोक कृत अहग श्लोक कृत श्लोक कृत अहग श्लोक कृत अहग श्लोक कृत अहमस्मि प्रथमजार्तास्य अहमस्मि प्रथमजार्तास्य पूर्वं देवेभ्यो अमृतस्य नाभाये यो मा ददाति स हि देवमावाह अहमन्न मन्न मदन्तमाद्मि अहं विश्वं भुवनमभ्य भवाम् सुवर्णज्योतिः य एवं वेद इत्युपनिषत् सहनाभवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः हरिः ॐ सो तैत्तिरीय उपनिषद् डन ट्वाइस थ्राइस Please practice, practice, practice to keep up that rhythm and concentration. Okay. Now we go to Ishavasyopanishad, page 7 in the Samskritam book. Last time we just read few shlokas, only reading. Again we'll do that, 7 shlokas reading, then chanting. Practice. Telugu page number 9. 19, 7 Sanskrit. Purnamadha Prashanti Mantra. Please repeat. Om Purnamadha Purnamidam Purna Purnamudachyate Purnasya Purnamadaya Purnamevavashishyate ॐ शान्ति शान्ति शान्तिः हरिः ॐ ईशावास्यमिदगम् सर्वं यत्किञ्च जगत्यां जगत् तेन त्यक्तेन भुञ्जीता माग्रदः कस्य स्विद्धनम् कुर्वन्नेवेह कर्माणि जिजीविषे चतगं समाह एवं त्वयि नान्यतेतोऽस्ति न कर्म लिप्यते नरे असुर्यानामते लोकाः अंधेन तमसा वृताः तागं स्ते प्रेत्याभिगच्छन्ति एके चात्महनो जनाः अनेजदेकं मनसो जवीयो नैनद्देवा आप्नुवन् पूर्वमर्षत् तद्दावतो ज्ञानत्येति तिष्ठत्तस्मिन्नपो मातरिष्वा दधाति
తదేజతి తన్నేజతి తద్దూరే తద్వంతికే తదంతరస్య సర్వస్య తదు సర్వస్యాస్య బాహ్యతః యస్తు సర్వాణి భూతాని ఆత్మన్యేవాను పశ్యతి సర్వభూతేషు చాత్మానం తతో న విజుగుప్సతే యస్మిన్ సర్వాణి భూతాన్యాత్మైవాభూ ద్విజానతః భూతాన్యాత్మైవాభూ ద్విజానత యస్మిన్ సర్వాణి భూతాన్యాత్మైవాభూ ద్విజానతః Here's I has to be added if it is split. Otherwise, bhutani atmai. Bhutani atmai va bhudvijanataha. Like that. Yasmin sarvani. Bhutani atmai va bhudvijanataha. Bhutani atmai va bhudvijanataha. తత్ర కో మోహ కశోక ఏకత్వమను పశ్యత సపర్యగా చుక్రమ కార్యమౌ వ్రణమస్నా విరగ్ శుద్ధమపాప విద్దం ఓకే దట్ ఈస్ ఎయిత్ దిస్ వన్ అప్ టు సెవెన్ వి విల్ వి హావ్ రెడ్ లాస్ట్ సెంటెన్స్ వన్స్ మోర్ సెవెన్ యస్మిన్ సర్వాణి భూతాన్యాత్మైవాభూద్విజానతః భూతాన్యాత్మైవాభూద్విజానతః వన్స్ మోర్ సి కీప్ దట్ ఇన్ మైండ్ భూతాన్యాత్మైః సో భూతాని ఆత్మైవాభూద్విజానతః భూతాన్యాభూతాని ఆత్మైవాభూ ద్విజానతః వెన్ ఈ సంధి వస్తే భూతాన్యాత్మై ఇన్స్టెడ్ ఆఫ్ ఇకార ఇట్ బికమ్స్ అకార భూతాన్యాత్మైవాభూ ద్విజానతః వన్స్ మోర్ భూతాన్యాత్మైవాభూ ద్విజానత వన్స్ మోర్ ఫుల్ సెంటెన్స్ యస్మిన్ సర్వాణి భూతాన్యాత్మైవాభూ ద్విజానతః వన్స్ మోర్ భూతాన్యాత్మైవాభూ ద్విజానతః తత్ర కో మోహ కశోక ఏకత్వమను పశ్యతః yes now let us try ఓం ఈశావాస్యమిదగం సర్వం యత్కించ జగత్యాం జగత్ ఓం ఈశావాస్యమిదగం సర్వం యత్కించ జగత్యాం జగత్ తేన త్యక్తేన భుంజీత మా గృధః కస్య స్విద్దనం తేన త్యక్తేన భుంజీత మా గృధః కస్య స్విద్దనం ఈశావాస్యమిదగం సర్వం యత్కించ జగత్యాం జగత్ వాస్యమిదగం సర్వం యత్కించ జగత్యాం జగత్ తేన త్యక్తేన భుంజీత మా గృధః కస్య స్విద్దనం భుంజీత మా గృధః కస్య స్విద్దనం కుర్వన్నేవేహ కర్మాణి
कुर्वन्नेवेह कर्माणि जिजीविषे चतगं समाह जिजीविषे चतगं समाह कुर्वन्नेवेह कर्माणि जिजीविषे चतगं समाह एवं त्वयि नान्यतेतोऽस्ति एवं त्वयि नान्यतेतोऽस्ति न कर्म लिप्यते नरे न कर्म लिप्यते नरे कुर्वन्नेवेह कर्माणि जिजीविषे चतगं समाह एवं त्वयि नान्यतेतोऽस्ति न कर्म लिप्यते नरे. Now full sentence, be careful, attention. Kurvanneveha karmani jijivishe chatagam samaha. Neveha karmani jijivishe chatagam samaha. Evam tvayi nanyate tostina karma lipyate nare. वं त्वयि नान्यते तोऽस्ति न कर्म लिप्यते एवं त्वयि नान्यते तोऽस्ति न कर्म लिप्यते नरे स्ति दीर्घं ओन्ली अ नॉट आ स्ति जस्ट रिवर्स एवं त्वयि नान्यते तोऽस्ति न कर्म लिप्यते नरे त्वयि नान्यते तोऽस्ति न कर्म लिप्यते बी अटेंटिव नान्यते तोऽस्ति न कर्म लिप्यते नरे न्यते तोऽस्ति न कर्म लिप्यते एवं त्वयि नान्यते तोऽस्ति न कर्म लिप्यते नरे स्ति न कर्म लिप्यते असुर्यानामते लोका अन्धेन तमसावृताः असुर्यानामते लोका अन्धेन तमसावृताः नामते लोका अन्धेन तमसावृताः तागंस्ते प्रेत्याभिगच्छन्ति प्रेत्याभिगच्छन्ति तागंस्ते प्रेत्याभिगच्छन्ति एके चात्महनो जनाः एके चात्महनो जनाः महनो जनाः असुर्यानामते लोका अन्धेन तमसावृताः असुर्या अनुदात्त न स्वरित म अनुदात्त किंदकि असुर्यानाम यस असुर्यानामते लोका नामते लोका नामते लोका
असुर्यानामते लोका अंधेन तमसावृताः अंधेन तमसावृताः असुर्यानामते लोका अंधेन तमसावृताः व्रियानामते लोका अंधेन तमसावृताः. विल स्टॉप हियर. प्लीज प्रैक्टिस. ओम शांति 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 हरि ओम तत्सत श्री राम कृष्ण प्रणमस्तु.